विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा
शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुम् विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा